उमाकान्ताय कान्ताय कामितार्थप्रदायिनें श्रीगिरीशाय देवाय मल्लिनाथाय मङ्गलम् सर्वमङ्गलरूपाय श्रीनागेन्द्रनिवासिनीं गंगाधराय नादाय श्रीगिरीशाय मङ्गलम् सत्यानन्दस्वरूपाय नित्यानन्दविदायिनीं श्रुत्याय सुगम्याय श्रीगिरीशाय मङ्गलम् मुक्तिप्रदाय मोक्षाय भक्तानुग्रहकारिणीं सुन्दरेशाय सौम्याय श्रीगिरीशाय मङ्गलम् ओम सर्वमंगलमांगल्ये शिवे सर्वार्धसाधके शरण्ये त्र्यंबकी देवी नारायणी नमस्तुते। ओम नमः पार्वतीपते महादेव। गाड़ी एक्कोस्तदे ओम उमाकान्ताय कान्ताय कामितार्थप्रदायिनीं श्रीगिरीशाय देवाय मल्लिनाथाय मङ्गलम् सर्वमङ्गलरूपाय श्रीनागेन्द्रनिवासिनीं गंगाधराय नादाय श्रीगिरीशाय मङ्गलम् सत्यानन्दस्वरूपाय नित्यानन्दविदायिनीं श्रुत्याय सुतिगम्याय गिरीशाय मङ्गलम् मुक्तिप्रदाय मोक्षाय भक्तानुग्रहकारिणीं सुन्दरेशाय सौम्याय श्रीगिरीशाय मङ्गलम् सर्वमङ्गलम्